सर्वविघ्न विनाशाय श्रीगणाधिपतये नमः अभिनवस्तु अभिनवस्तु हे भारम भवतु भवतु परमेश्वर तमर्वसि वरुषे स्तंभ सततम ओम गणानां गणपति हवामहे गणं गणपति हवामहे गणपति हवामहे सोमः आहमजामि गर्भध्वंगमात्मनं मदारूढं गणपतये नमः गणपति मावाह्य गणपति उत्तरागतों नमः बहुमावाह्यामि गुणोत्तरागतों धूमावाह्य धूमावाह्य नमः ग्रामदेवती मावाह्यामि उत्तरागतों तागताय हवताय सायाके पछु बसिन ओम गणानां त्वं गणपति हवामहे ज्ञानं त्वं देवति हवामहे निधीनां त्वं गणपति हवामहे वसुमहामदामि गरुडमात्मनं गरुडप्रत्यादवतंसुवासं नमः पादासनं पुष्पीकरमः पादहुतार्थे पद्यर्घ्यवासंसः सर्वाङ्गे गन्धो नमः पुष्पान्भूषुडः धूप स्वाहा गन्धिधूपम् ओम परमात्मा नमः ओम अग्नि ज्योति सूर्य ज्योति चंद्र ज्योति समर्पयामि अर्पणमस्तु नमः धूप दीपार्थेयात्मनः नैवेद्यं सर्वक्षणं दुर्गणमशैवतानं नमः ओम नमो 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 धर्माय नमो ज्ञानाय नमो वैराग्याय नमो ब्रह्माय नमः ओम गणानां गणपति हवामहे गणपति हवामहे उपहागमित्यं स्वप्राणाय स्वप्नपानाय स्वप्नोदयसुराय स्वातम नमः स्वाहा मुखवास तंबुलं नमः तंबुलार्धया समस्वधा उंगाय देहि यशो देहि श्रियं देहि त्वमेव च पुत्रं पौत्रं प्रपौत्रं च देहि मे गणनायक यस्य लोकनिचिता मेघा सिन्धुसागरो निम्नगाः कुखौजे समुद्रचत्वारो तस्मै तोयात्मने नमः सूर्यसोमङ्कार बक्षुकार्यावे ते प्रयच्छन्तु ममायुः बलदाग्रहम् ओम इंद्राग्निजमनृत्यं वरुणधाधिपशङ्करपतंसंकमं सर्वदा स्थाने च नमस्तु जगरूपशुद्धपदायिनी स्थानकामप्रदेशकामङ्गलकन्या वाहितभट्टकर्णासुद्राभद्राखद पुष्पाञ्जुषरपति दान हाथ देऊ ना ओम नमस्कार करा।